श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीवसुमतीशतकं कविताजितकल्लोलिकन्यकाकान्तवक्षसे करुणादिगुणाढ्याय कमलानिधये नमः। वन्दे वेङ्कटशेषदेशिकमणिं वैदुष्यवारान्निधिं वंशे वत्सगुरोः कृतावतरणं यस्यादितुङ्गे ह्यदि वर्णेयं वसुदासवाजिवदनः सा श्रीगुरूणां ततिः सा च श्रीकविता मनोहरतमा चक्रुर्विहारान् बहून्। वसुमती वरदा त्वं पूर्ववर्णं गृहीत्वा मयि भव समुदित्वं शिष्टमे तन्ममास्तु। अथ किल भवदीयां स्तोत्रचर्यां विधातुं मम मतिरतिपुण्या सम्भवित्री दरिद्री। वसुदे सुदेव मम भारती त्वया कृपया कृतानिल भविष्यति ध्रुवं वसुधा ततश्च भवती भविष्यति त्यखिलं विभाति तव नाम्नि मे वने। तव श्रवणतो भवन् तव जगौ सुतायाः कथां ततः श्रवणजस्तव स्तव मनर्घभावं गुरुः। अहं श्रवणजन्मवाहन् हि तथापि वक्ष्यामि तत् कतिश्रवणजाताय मम मनीषया प्रेरितः। मार्कण्डेय महर्षिणा तव कृतं पित्रा तपः किं महत् किं वा श्रीनिधना तव प्रिय इति प्राप्तेन कीर्तिं कृतं किं वा श्रीनिधि राघवेन रचितं तुष्टुषता त्वं मायया सर्वतात्र रसे त्वमेव निपुणा मातसम्मादिं वद। विश्वम्भरः स भगवान् भवतीं बिभर्ति विश्वम्भरानुभवति तममुं बिभर्ति हा हन्त निश्चितममुं भवति बिभर्ति विश्वाभरः स भविता कथितोऽन्यथा चेत्। वराहरूपी स पुरा मुरारिः त्वां प्राप्य जायामस मस्तवेति मनोहराकार रमानिवासः त्वामेति जायां तुलसीवनेऽस्मिन्। स्नेहाभिषिक्तं यदि वैरमास्ते न तच्चकास्तीति भुवि प्रसिद्धं स्नेहाभिषिक्तं मधुवैरिणस्ते भूषासु वैरं नितरां विभाति। अदरमधुनिसक्तं मध्वरिं मारबद्धं कलयसि कथमेनं मातरत्यन्तचित्रम्। अथ किल तव सङ्गात् श्रीनिधेरस्य चाभूत् अघटितघटकत्वं वर्णितं मारजेन। स्वरूपन्ते मातः कतिचन जना मन्दधिष्णाः गिरीन्द्रैर्वृक्षौगैरपि च निचयैर्मधुरमृदां विलोकन्ते लेखप्रियपथपुरीं तामपि रसे त्वदीयान्तः कोणे क्वचिदपि गतां नैव किमिदम्। विश्वम्भरासि निखिलासि तथापि मातः केनापि हन्तललितेन मनोहरेण रूपेण तेन दयितेन तथाविधेन श्रीलेखामार्गनगरे विहतिं तनोषि। अम्ब त्वां किल नायकस्य निकटे भान्तिं मनोहारिणीं दृष्ट्वा नन्दतुमेव याति नियतं लक्ष्मीः सपत्नी तव। यो भूम्याः पतिरुन्नतो विजयते तस्मिन् हि लक्ष्मीः स्थिरा तस्मात् त्वामवलम्बते स्थितिरियं तस्याश्च तस्मादिदं। वसुन्धरे त्वां श्रवणोद्भवोऽयं सम्प्राप्य ततः फलानि आदाय तेभ्यो वसु तत्स्वरूपं लक्ष्मीमुरः पेटिकया बिभर्ति। लक्ष्मीपतिः सन्ननगां महीं त्वां स मातरादाय मुकुन्दसूनोः वसुन्धरानाथपदं प्रपेदे नो चेदिहाकाशपुरीपतिः स्यात्। त्वामेकां वसुदे मृकुण्डतनयः कन्यां मनन्यां ददौ श्रीमच्छीपतयेन चान्य दददत् यद्वाददातेन किम्। एतेनैव सा गाम्भुवं च भवती दानेनं सम्यक् ददौ इत्येवं भुवने तु कीर्तिरभवच्चित्रा त्वदीया दया। मधुराधरणी गिरस्ते मधुजिदपि श्रोतुमुत्सको नितरां श्रवणे जनिमत सुरपत नगरीनाथत्वमप्याप। अहोरात्राभिख्ये सरसि शुभदं श्राणकरणम् अहोरात्रं ध्येयं किमपि तटकं तस्य सरसः। अहोरात्रं यत्तत् कनकरुचिकृष्णेन घटितम् अहोरात्राभिख्यां युगपदिवं युक्तां प्रतयति। पुराणपुरुषप्रिया पुरभिदादिभिः पूजिता पुरन्दरपदप्रदा निजपदं सकृत् ध्यायतां। पुरातन सरस्वतीं पुलकितां गुणैस्तन्वती पुनातुदिति सम्भव प्रतिभटाद्व पुर्यालया।
कान्ताप्रियो यदि भवेत्तनयोऽपि सान्ध्याः त्याज्यस्तदा किल सतीति निगदते सा सान्ध्यास्तवाम्ब नरकारि सरोजनेत्रे ह्यद्यास्त्यजन्ति नरकं नरकम्बभक्ताः स्वयं मधुरभासिनी मधुहरं सदा सेवसे भवेन परिपूजिता भवमहो लुनासि स्वयम् अभूमिरपि मद्गिरामात च भूमिरित् युच्यसे कथं नु तव वैभवं कमललोचने वर्णये अनन्त इति नामवान् स्वयं सावनन्ता गिराः स्तुवन्ति तममुं ततोऽप्ययमनन्ततल्पे रतः अनन्तगिरिनायको भगवति त्वयानन्तया मुकुन्दसुतबालया स्वसमयात्र सम्मोदते भूमिस्त्वं यमुना ततः कचभरं गङ्गा च मन्दस्मितं कावेरी मधुरं वचो जननी ते वैहायसी मध्यगा भूषा स्वर्णमुखी युगी च कुचयोस्तद्वपयस्विन्यसौ इत्थं पुण्यनदी मयीमिव रसे त्वां सीवते श्रीनिधिः गतिस्त्वं देवानां गगननिभमध्या गणकुचा तथा अनन्ता नाम्ना कटितटगदिव्याम्बरवती सनक्षत्रा पुष्पैर्नयनयुगली पुष्करवती सती मातः सत्यं गगननगरीं पाति भवति विष्णुपदपत्तनेऽस्मिन् विष्णुपदे विष्णुपत्रि जगतस्त्वम् अस्येषानायुक्तं विहरसि धेनुर्हि कामितार्थस्य दक्षिणस्य तव दक्षिणः करः दक्षिणां विनतरक्षणे क्षमे त्वां विनिर्दिशति विक्षिपन्नगं नान्यदस्ति किल दद्विवक्षितं स्थिते मनसि यो नरो मम करोति मुग्धे स्मृतिं तमेनमपि चान्ते जैः परिवृत्तेऽपि देशे मृतं नयाम्य मम तत्पदं न खलु ते विषादो भवेत् इति स्वयमसौ जगौ ननु पुरा त्वया माधवः श्रीमादाण्डधरस्वयं जगदिदं प्रायोपराधैर्युतं शिक्ष्यं वातनुरक्ष्यमित्यति तरमारूढडोलो हरिः अन्त्यं साधु ततो विचार्य भवतीमस्मिन् स्थले जागृतिम् अङ्गीकृत्य ततोचितां प्रणयिनीं नित्यं क्षमां क्रीडति रक्षे क्षमां क्षमावान् इति किल वाणी पुरातनी मातः अयमत मादृशरक्षण दक्षस्त्वां हि क्षमां प्राप्य श्रुतिजातगीतविभवा स्वतिश्रुतिसज्जातगीतविभवात् अथ च ततोऽपि विशेषात् श्रुत्यन्ताचार्यगीताविभवा त्वं सुदाशपथपत्थनं वसुधया धृतं व्राजते बुधाशयविनोदनं वसुधया च तद्भूषितं मुदाशयपदादिकं यदि न कर्तुमीहा जनाः सदाश्रयमिदं तदा नमत गच्छता कल्मषाः यस्त्वां दत्ते धरणिमहिमा तस्य वक्तुं न शक्यः तत्र श्रीमान् फणिपतिरसौ धारकस्ते प्रमाणं यरस्त्वं वक्तुं तव वहनतो धन्यमास्ते सहस्र द्वन्द्वश्रीमानिव रसनया सन्ततं लेलिहानः तव किल तनया त्वं प्राप्य कन्या पयोदेः अनवधि कृपया सा पूरिता सक्षमाभूत् इदमिह करटस्योदन्त्यमप्याशरीणाम् अधिपवनजमुक्तं जनतां भाति मातः गोरूपमम्ब ददति भवति कदाचित् साकं सुरैः सकललोकपतेः समीपम् आसीघ्नता स च तदा त्वयि वत्सलः सन् गोपालबालकपदं स्वयमाललम्ब श्रीधन्विनव्यपुरभाग्यविपाकजाता श्रीविष्णुचित्ततनयेति रसे कदाचित् दिव्यं सुगन्धमतुलं निजकुन्तलानां दत्त्वा समेषु दयितस्य मनश्चकर्ष भागीरथी च भवती च पदाम्बुजाता जाते पुरा मुररिपोरिति किन्वदन्ति पूर्वा तु तत्र लवनाकरसङ्गताभूत् मातः परा लवनमेव निराचकार मान्ये मानिधिमारकेलिदायिते मारारिमानप्रदे मायावारिणि मायया मधुरिपो सम्मोहिनी स्वामिनी मालालालिमूर्धजातमहिते मन्दारवासैर्नते मातर्माधवी मञ्जुलाधरदले मन्दं दयेथा मयि महीयसीत्यनुरागेण
महीत्यत्र महीति मह्याम् अधीमहि त्वामथवानुमातः अनीयसीं त्वामुदरेत्युदारे मुरारे दारा सदये वदत्वं मातर्विचित्रं वसनं भवत्याः निदानमासील्य वनस्य नित्यम् अहो कथं वा भवदोदनोऽयं नित्यं विहीनो लवनेन भाति जलजलोचनयाचलायानया बलिविलोपनलालनलोलया विमलया बलया बलकान्तया विमलतां हृदयं ह्यवलम्बते नान्यत् प्रसादनचनं तव भूषणं तत्त्वामेव भूषणमहं तव निश्चिनोऽस्मि आत्मानमम्ब वसुधामिहि भूषयन्ति यद्व्योमपत्थनगता वसुदे विभासि असुरसरणि वाजो नैव मां वेत्तुमीशाः सुरसरणि निविष्टा वेत्तुमीशा भवन्ति इति किल परमार्थं बोधयन्ति बुधौघं सुरसरणिन गर्यामम्बवासं करोषि बबन्धवस्त्रं वसुदे त्वदीयं ममन्तचैनं भगवान् कदाचित् द्वयं च लक्ष्मीं गलितामवाप्तुं तदा तस्य निदानमासीत् पश्यत्स्वम्ब सुरेषु भर्तुरभजद्वचो रमा सा धृतं त्वां नामत्र चिरात् पतिं च तनयान् संवाक्य सम्पुष्यसि तत्कावायुवयोर्गरीयसि पदे संस्थापनीया बुधैः स्यादित्यत्र वदन्तु शास्त्रनिपुणा मौनं भजामो वयं वक्षो भजत् प्रत्युरीतीयमन्तोः रक्षोदिपस्याप निकेतनं सा विष्णोः पदं त्वं परित्यजन्ति विष्णोः पदे यासि पुरे विहारं दरे सुधाधार इहादरस्ते लक्ष्मीधरं मोहधरं विदत्ते दराभिलोलोप्य दराभिलोलः दरातले येन विराजतेऽसौ तवाम्बरादेश कदाचिदम्ब कन्याभिदं रत्नमवाप्यधन्यः त्वया धरणया धरणीपतिः सन् तदम्बरश्रीपुरनित्यवासः पादाम्बुजाते तव मातरे ते पूर्णाम्बुजातादपि पूर्णशोभे यतस्ततो युक्तमिदं सुवाते मनाङ्गतस्यापि महत्फलानि वासः समस्तं लवणास्पदं ते पाकः कथं वा लवणैर्वियुक्तः तदस्तु वासस्थलमप्यताम्ब तवा प्रवेश्यं लवणाभियुक्तैः लवणतिरस्कारपरं लावण्यास्पदं मनोहारि उदति वसनं महो नः कारुण्यैकोदधिः प्रियं दिशतु कलानिधिमनोहरं कमलकोमलं निर्मलं विलोचनमधुव्रतं विकचनासिकाचम्पकं मनोजविजयास्पदं महितकर्णदृश्यं मही त्वदीयमिदमाननं कथमिहम्ब वर्ण्यं मया अंचितमखिलैर्लेखैः चिन्तितफलदं चिरन्तनं तेजः सच्चितः सुकृतैः सेव्यं वञ्चितपापं यत्पुरे किञ्चित् करद्रुतकेलीकमलं कल्पककल्पं मनोहराकल्पं करुणानिकरविकारं किञ्चितेजो वियत्पुरे वसति यस्मिन् विहरति हृदयं व्योमपुरी नायकस्य तत्किमपि विहरति वियत्पुरेऽस्मिन् विहरति तदिदं पुरं च मम हृदये अम्बुदिवसनामम्बुजवदनां नितम्बरमणीयाम् अम्बरनगरी विहतिं शम्बरसंहारि सम्पदं नौमि पञ्चशरपञ्चबाणीं वञ्चनसमये निजस्य दयितस्य पञ्चसुरपादपालिं चिन्तनसमये निजस्य भक्तस्य नारायणप्रियतमां नयनाभिरामां नागादिनाथविनुतां नलिनायताक्षीं नानाविधां गुणगणैर्नमतां शरण्यां नाराधयन्ति हृदये न हि ते मनुष्याः राकानिशाकरमुखीं रमणीयरूपं रामायणादिगदितां रसभव्यलीलां रामकुलोत्तममणिं रघुनाथपूज्यां राजाधिराजविरुतां रसना गृणातु शरीरिणीं कृतमुखैः सदा संस्तुतां कृन्तान्तपुरवञ्चिकां कृषिमतां फलाकल्पिकां कृशोदर सुदर्शनां कृतसमस्तलोकप्रियां कृपाणसमकुन्तलां कृतवतां यदि स्वस्ति नः जननि नरकहन्तुः प्राणकान्तासि सा त्वं स्वयमपि
द्वेषिणी संश्रितानां तदपि नरकमात्येत्यत्र संज्ञां ततोऽसौ कथमपि मम मत्ताहन्त गृह्णाति जीर्णां मार्तन केवलमसा उरसि त्वदीये बेजे रतिं कठिनपीनकुचाभिरामे येषा रमापि रमणोरसि वासमेति तत्तादृशत्वदुरसः परिरम्भनेक्षुः भोक्तुं त्वमामहमुत्सुकः तदुचितं साकूतमेतत् कथं भक्तं निर्लवनं किलात्र भगवन् मा भुक्ष्व भक्तामिमां यस्मान्मे लवनो दधिर्वसनात्तामालम्बते किन्विदं तच्छात्रापनयाम्यतीति युवयोर्हासोद्गमः पातु नः। मार्कण्डेयसुते मनोहरसि मे मन्मान साधुद्गतः चन्द्रोऽयं विजितो भवन्मुखसरो जातेन नित्यं यतः स्वामिन् यादव मन्मतो मनसि च सर्वाङ्गशोभान्वितः नासीत् किं भवता ततो हरसि मां नातेति रम्यारतिः वसुमति सुमते किं द्राम्यसि स्वर्णवर्णा भवसि त्वदिव च त्वं नाम्न्यपि न्यूनवर्णः न खलु नाम्नि स्वर्णवर्णोऽपि दाम्नि श्रुतिगणगुणितोऽसि यं त्यम्ब पातु स्मितं ते मान्यां मनोहरतमां मधुकैटभारेः मानातिलङ्कि विभवां महनीयमूर्तिं मालाभरैर्विलुलितां मधुतुल्यवाणीं मायातिरस्कृतिकरीं मनसा स्मरामि कामारिपूजितपदां कमनीयगात्रीं काङ्कादिगानि ददितीं कटकागतानां कान्ताय कामविहतो कलिदातिमोतां कामानवाप्तुमधुना कलयामि काञ्चित् अनोरणीयान् महतो महीयान् भजत्यजस्रं भगवान् मुरारिः अनियसीं त्वामुदरेऽप्युदारे महीयसीं त्वां जगने स्तने च कान्ते कोपवतीव भासि किमिदं को वापराधः कृतः किन्नामम्बरहारिणेति हरिणाह नो भाषसे वामया व्यक्तं चिन्तय सन्त्यजातचरुषं या त्वं मया स्थापिता नित्यं ह्यम्बरपत्तने मदवनीत्येवं प्रिये शंसति गोपीजनस्य मम चाप्य हरोऽम्बरं त्वं स्तेन त्वमम्बरपुरः परिकीर्तितोऽसि भूमौ च सक्तमनसः कथमन्ययेतं कीर्तिस्तवेति कितवेति ददासि वाचं जननि वसुमतीं त्वां श्रीनिवासस्य कान्तां यदि पुनरनपायां संविहायत्र कञ्चित् वसुलवपरिदुप्तं तल्लवं प्राप्तुकामः परिसरति जनोऽयं तत्तवैवापराधः सुबन्धुस्त्वं मातः मुररिपु मनो मारजननी त्वदीयः पापानां मम भवति चोरो हि महिमा सदा हर्षं मागं जनयति नतिस्ते चरणयोः ततस्यां लोकेऽस्मिन्नवनि भवभूतिस्तव दृशा त्वदुपसदनात् पूर्वं शोकस्तश्च विशोकता निखिल दुरिताटोपक्षेपपक्षमासि सकृन्नता इति किल विदत्यासीदम्ब त्वयि प्रणयान्विता जलधितनया जन्म त्वत्तो यदापविदेहभूः ऐन्द्रं विमानमधिरुह्य समुज्ज्वलन्ति इन्द्रेण सर्वजगतां दयितेन साकम् इन्द्रादिदेव विनुतामवलोक्य मातः इन्द्रप्रियेति भवतीं निजगाद वेदः आन्दोलिकासु भवतीं जनना वहन्ति चाकाशपत्तनगतां धरणीं स्मरन्ति आनन्दमम्बनीतं हृदये भजन्ति चारोहयन्त्यत च भात्यवरोहयन्ति त्वां यो वहेत बहवः किल तं वहन्ति तत्र प्रमाणमिह मे भुजगादिपोऽसौ यस्त्वां निजेन शिरसा विनतो ददानः सर्वैरमीभिरधुना ध्रियते महेते द्विजेषु हंसो भवतीं ददाति द्विजेषु कुण्डलिनां निहन्ता नातं त्वदीयं युवयोः प्रतीतं स्फुटं हि लोके पृथुतारतम्यम् ऐन्द्रे चन्द्रप्रभायामपि भुजगपतौ साकमेतेन यान्ति मय्यस्मिन् वाहभूते कमलमियमहो वाहमापेति युक्तं लङ्कापुर्यां किलासीदधि कमलमलं स्वामिनी या सतीनां तस्या माता हि सेयं स्वयमिति हनुमान् दर्शयत्यादरेण राजते गजवरे विराजते राजराजनत पादपङ्कजे नायको गजगति सिंहसङ्गा त्वं तु हंसगमनेति
साम्प्रतम् आन्दोलिकान्तरवनी रमणं युवानामासाद्य साधुदिशना समयं च सायं दृष्ट्वा रतिं कलयितुं कृतकौतिकेयं तत्र क्षमेति भवतीमवलोक्य धृत्वा पुत्रागमम्ब पुरुषे पुरतोऽधिरूढे सन्नाह मंसमधुरे भवती ददाति किन्नाम तेन सह वाहनता गता स्यात् यन्नाम गोपवनितासु सत्तदा क्षमावन् सुभग तुरगवाहे नायकेऽस्मिन् त्वदीये त्वमसि ननु पुरस्तान्दंसरं ये निविष्टा तुरगमुख तवैतदुच्यते युज्यतेतो तुरगवदनभेतुश्चेति मन्दस्मिता स्याः रथस्यान्तःस्थायां त्वयि जननी भव्ये तव पदे ययौ तस्यां वीथ्यां रतयितलसन् वर्तत इति जनानां व्यहारे बहिरपि यथा स्थानमभजन् भजन्यन्तस्तत्त्वं कथमिति दरे चित्रचरिते मुकुन्दतनयात्मजां मृगकिशोरम्येक्षणां मृदुस्मितमनोहरं मुदितभक्तपापाचलां मृदादपरपुरूपिणीं मृगमदादिगन्धोज्ज्वलां मृडादि विबुधेडितां मृदुरहं सदा भावये न जाने कानादं न च फणिपते सां च फणितिं न वा मीमांसा तां न च रसमयीं काव्यसरणीं न चातो वेदान्ते क्वचिदपि किमप्यम्ब कथये कथं वेदान्तान्तर्विरचितनिवासां भगवतीं काञ्च्या भवत्याः कमनीयरूपां कन्यामयं काञ्चन काञ्चनाङ्गीम् आसाद्य बाहान्तरभव्यदेशे निवेशयामास मुदा पतिस्तां कस्त्वं पुराणः पुरुषोऽस्मि सोऽहं तज्ज्ञायते नाम तु तत्तदेव किमर्थमागः तव कन्यकार्थं किं ते सुतः किं नु सुतोऽस्ति तस्य कन्यां त्वदीयां परिणीय तस्यां पुत्रं ततः पौत्रमहं लभेय हा हा किमेतत् किमु कामयेत् कान्त्यातिबालास्तविरं प्रयाहि सा चेत् सकामा मयि देहि मुह्यं नो चेदहं यामि धरे मुं पितामहं पश्य पितः स एषः पितामहस्यापि पिता पुराणः त्वयुन्मना एष समागतोऽत्र कामात्मनः पूरय काममस्य बालासि सत्यं न मतिः सतीं ते पुराणपाके लवनं न दातुं दक्षा तदन्यं भज याहि याहि नमो नमः पुरुष याहि याहि ब्रूषे पुराणं किमहो नवीनं युवानमेनं जनकप्रभो वा न मे प्रभो वां किल सम्भ्रमोऽयं प्रमाद्य जाता युवयोर्गिरीते एवं समाप्ते तव ते पितुश्च तवापि कान्तस्य गिरां प्रवाहे निमीलिताक्षे तव तातपादे विस्फारिताक्षे तव च प्रियेऽस्मिन् ब्रह्म्यादयस्ते विबुधा मुनीन्द्राः साकं सुह्यद्भिरसमुपागतास्तं देशं पराकाशमिवावलोक्य तं विन्नगर्नामयुतं विधाय अत्यद्भुतं निस्तुलमाप्तगीतं मासे तुलानाम्नि भवद्विवाहं विते निरेते प्रतिवर्षमेवं तथैव कोलाहलतो दिनापि विलोक्यते विश्वहिताय विश्वेन चैवं विहतिं विदत्से पार्श्वे विदाय भवतीम परत्रं तं ते तातं च सादरमयं भगवान् विदाय आनन्दवृद्धतनुरुन्नतदर्शनीयः पादानतानभिमतार्थयुजो विदत्ते श्रियो जन्मदेशं पयो जायताक्षः स्वयं नाम बेजे पदं स्वं विहाय भुवो जन्मदेशं भवत्यास्तु सोऽयं निजेनापि साकं पदेनापि मातः क्षमेति विश्वम्भरनायिकेति स्थिरेति रत्नाकरमेखलेति दरेति विश्वेति वसुन्धरेति त्वामीरयन् कालमहं क्षिपेयं त्वद्रक्षणार्थं पुरुषोत्तमोऽयं कूर्मो भवद्वन्त तथा वराहः प्रीतिः पराचेत्रवरो वरत्वः सम्पर्कदोषं गणयेन् मनुष्यः वसुमती भवती शुभदायिनी भवभयामय वज्जनताहितं कलयितुं ललिता ललनाकृतिः वसुपतिं वसुदेवसुतं व्यदात् बाला बालसरोजसुन्दरमुखी बालेन्दुतुल्यप्रभा नीला बाला दिनेशकान्तिभरितैः सम्भूषिता भूषणैः
कालाक्षेपमुनीश्वरस्य तनया कोलादृता देवता कालान्मे निखिलान् करोतु कृपया सम्मोद सम्पूरितान् बाला कापि मनोहरा विजयते नीलालकालाङ्कृता मालापूरितकण्ठदेशमधुरा लीलासखी श्रीनिधे कालाम्बोदरकान्तिरम्यवपुषो वेलाति गच्छन्ति भूहि कालाक्षेपमुनीश्वरस्य तनया लीलालिता सन्ततम् वसुमती शतकं रचितं मुदा वसुमती जनकेन कवीन्दुना वसुमती सित सर्वफलप्रदं वसुमतीतलभूषणमेकताम् इति श्री वसुमती शतकं समाप्तम्।